ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ ಆತ್ಮೀಯ ವೀಕ್ಷಕರೇ ಈ ವಿಡಿಯೋದಲ್ಲಿ ವೈಶ್ವದೇವ ವಿಧಿಯ ಮಂತ್ರಪಾಠವನ್ನು ಮಾಡೋಣ ಮೊದಲಿಗೆ ಆಚಮ್ಯ ಪ್ರಾಣಾನಾಯಮ್ಯ ದೇಶಕಾಲವು ಸಂಕೀರ್ತ್ಯ ಈ ಸೂತ್ರಕ್ಕೆ ನಾವು ಏನು ಮಾಡಬೇಕು ಅನ್ನೋದನ್ನು ನಾನು ಈ ಹಿಂದೆ ಪಂಚಗವ್ಯ ವಿಧಿಯಲ್ಲಿ ನಿಮಗೆ ಹೇಳಿದ್ದೇನೆ ಅದೇ ಪ್ರಕಾರವಾಗಿ ಪುಣ್ಯಾಂ ಪುಣ್ಯಕಾಲೇ ಶುಭ ತಿಥೌ ಅಲ್ಲಿಯ ತನಕ ಮಾಡಿಕೊಂಡು ಹೋಮದ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಬೇಕು ಪುಣ್ಯಾಂ ಪುಣ್ಯಕಾಲೇ ಮಹಾಪುಣ್ಯ ತಿಥೌ ಮಮೋ ಪಾತ್ತದುರಿತಕ್ಷಯ ಶ್ರೀ ಪರಮೇಶ್ವರ ಪ್ರೀತ್ಯರ್ಥಂ दोषपरिहारार्थं वैश्वदेवहोमं करिष्ये ॐ देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् ॐ भूर्भुवः आवसथ्यो नामानमग्निं प्रतिष्ठापयामि इत्यग्निं प्रतिष्ठाप्य प्रागादि प्रदक्षिणमग्निं परिसमूहति ॐ स्वाहा जुषस्वनः स्वमिधमग्ने अद्य शो शोच बृहद्यजतन् उपास्पृश दिव्यगु सानुस्तूपैस्तगो रश्मिभिस्ततनः सूर्यस्य ॐ अधीतेनो मन्यस्व अनुमतेनो मन्यस्व सरस्वतेनो मन्यस्व देवासवितःप्रसुव ॐ अग्नये नमः ॐ जातवेदसे नमः जसे नम ओम अजिरा प्रभवे नम ओम वैश्वानरा नम ओ नरियापे नम ओतिराधसे नम विणेे नम मध्य ओं श्रीयज्ञपुषा नम गन्धपुष्पाक्षतान् समर्पयामि अग्निं प्रज्वलितं वन्दे जातवेदं हुताशनम् सुवर्णवर्णममलं समिद्धं विश्वतोमुखम् इत्यग्निं नमस्कृत्य ॐ चत्वारि शृङ्गा त्रयो अस्या पाधा द्वे शीर्शे सप्त हस्तासो अस्य त्रिधाबद्ध वृषाभोरौ रावीति महो देवो मर्त्यागो आविवेश इत्यग्निमध्यत्वा अंगुष्ठ परवा मात्रम हस्ते होती ओम अग्नए स्वाहा इदं नम ओम सोमाय स्वाहा सोमएम न मम ओम ध्रुवाय स्वाहा ध्रुवाए न मम ओम ध्रुवाय भूमाय स्वाहा ध्रुवाय भूमाए नम ॐ ध्रुवक्षितये स्वाहा ध्रुवक्षितय इदं नम ॐ अच्युतक्षितये स्वाहा अच्युतक्षितय इदं नम ॐ ईशानाय स्वाहा ईशानायेदं न मम ॐ जयन्ताय स्वाहा जयन्तायेदं न मम ॐ धर्माय स्वाहा धर्मायदं नममः ॐ धर्मरुचये स्वाहा धर्मरुचय इदं ॐ धान्वन्तराय स्वाहा धान्वन्तरायेदं नमम ॐ विद्यायै स्वाहा विद्याय इदं नमम ॐ अम्बिकायै स्वाहा अम्बिकाय इदं नम ॐ हरये स्वाहा हरय इदं नम ॐ गणेभ्यः स्वाहा गणेभ्य इदं नम ॐ गणपतिभ्यः स्वाहा गणपतिभ्य इदं नम ॐ वर्षाभ्यः स्वाहा varşabhyaidan namama om vishve bhyo deve bhastva vishve bhyo deve namama om sadhye bhyo deve bhastva namama om sarve bhyo deve bhastva सर्वाभ्यो देवताभ्य स्वाहा सर्वाभ्यो देवताभ्य इदं न मम ॐ फू स्वाहा अग्नय इदं न मम ॐ भुवः स्वाहा वायव इदं न मम ओङ् सुभ स्वाहा सूर्यायेदं न मम ॐ फूर्भुवस्व स्वाहा प्रजापतय इदं न मम ॐ अग्नये स्विष्टकृते स्वाहा अग्नये स्विष्टकृत इदं न मम अथाग्नेः पश्चात् भूमौ चतुरस्रमण्डलं कृत्वा बलिहरणं कुर्यात् ॐ ये भूताः प्रचरन्ति दिवानक्तम् बलि विदुदस्य प्रे ते बलि पुष्टिमोहरा मयि पुष्टि पुष्टिपतिर्दा स्वाहा सर्वे देवेभ्यो नमः सर्वे भूतेभ्यो नमः तृप्तिर पुनः ओम स्वाहा जुषास्वाना समिधा महग्रे अद्याशोचा ब्रह्याजातं धोमहर्णवन् उपास प्रजा दिव्यागंसा नस्तु पैस्तगो रश्मिभिः ततः ओम अधितेन्वा महगुष्ठा अनुमातेन्वा महगुष्ठा सरस्वतेन्वा महगुष्ठा देवा सविता ओम यत्ते अग्ने अने ते तेजस्तेनाह तेजस्वी भूयासम यत्ते अग्ने वर्चस्तेनाह वर्चस्वी भूयासम ये अग्नेतेनाह हरस्वी भूयासम मयि मिधां मयि प्रजां मयि अग्निस्तेजो दधातु मयि मेधां मयि प्रजां मयिन्द्र इन्द्रियं दधातु मयिमिधां मयि प्रजां मयि सूर्योभ्राजो दधातु ॐ मानस्तोकेतनये मान आयुषिमानो गोषु नमः वीरान्मोद्रभावीर्ष्मत नमसा विधेमते उदग्वा हुतभस्मं ग्रृीतवा ओजोसीति लाटे सहोसीति कंठे बलमसीति मूले भ्राजोसीति कंठपृष्ठे देवानां धामनामासीति नाभौ विश्वमसि विश्वायुरिति हृदये सर्वमसि सर्वायुरभिभूरोमिति शिरसि इत्यभिमृश्य मन्त्रहीनं क्रियाहीनं भक्तिहीनं हुताशनं यद्धुतन्तु मया देवा परिपूर्णं तदस्तु मे श्रद्धा मेधा यश प्रज्ञा विद्यां बुद्धि श्रिय बलम आयुष्यं तेज आोग्यम देश मेहव्यवाहन अस्तिम शरण मम तस्मा रक्षरक्षुताशन प्राथ्य गच्छ गच्छ सुरश्रेष्ठ स्वस्थानं परमेश्वर यत्र ब्रह्मादयो देवास्तत्र गच्छहुताशन यज्ञेश्वराय नमः यथास्थानम् उद्वासयामि अनेन मया कृत वैश्वदेवहोमकर्मणा श्रीपरमेश्वरः प्रीयताम् ಕರ್ಮಂತ್ಯರಾಚಮ್ಯ ಹರಿ ಹರಿಹಿ ಓಂ ಇದು ವೈಶ್ವದೇವ ಹೋಮದ ಮಂತ್ರಪಾಠ ಈ ವೈಶ್ವದೇವ ಹೋಮವನ್ನು ಹೇಗೆ ಮಾಡಬೇಕು ಅನ್ನೋದನ್ನು ಪ್ರಾಯೋಗಿಕವಾಗಿ ಮುಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ನೋಡೋಣ ನಮಸ್ಕಾರ